आचार्य महोदय भवान् ददातु अंकान्। अधुना सीताराम महोदयस्य कृते नमः स्वस्ति स्वाहा स्वाहा स्वधालं वषड्योगाच्च इत्येतेषु सन्दर्भेषु विभक्ति कः? नमः स्वस्ति स्वाहा स्वधा अलं वषड्योगाच्च इत्येतेषु सन्दर्भेषु विभक्ति कः? द्वितीया अस्ति, पंचमी अस्ति, चतुर्थी अस्ति। कः विभक्तिः? सीताराम महोदय भवतः कृते बहु सरल प्रश्नः। सरलः अस्ति नास्ति प्रश्नः? आचार्य महोदय न, यदि सीताराम महोदयः न वदति भवतः कृते एव प्रश्नः। नमः स्वस्ति स्वाहा स्वधा अलं वषड्योगाच्च इत्येतेषु सन्दर्भेषु विभक्ति कः? द्वितीया भवति, पंचमी भवति अथवा चतुर्थी भवति? माताजी अहं वदामि। सीताराम महोदय वक्तुं न इच्छति। सीताराम महोदय न वदति। अस्तु आचार्य महोदय भवान् वदतु। द्वितीय विभक्ति माताजी। द्वितीय विभक्ति भवति अहं वदामि चतुर्थी विभक्ति माताजी। माताजी करेक्ट। ददाति ददाति इत्युक्ते चतुर्थी। का वदति चतुर्थी? का वदति? चन्दनाजी चन्दनाजी। पुष्पा भगिनी अहं वदामि। अस्तु अस्तु पुष्पा उक्तवती। अस्तु चतुर्थी शुद्धं। चतुर्थी सर्वेभ्यो नमः। सर्वान् नमः, सर्वाणि नमः एतादृशं न वदामः। सर्वेभ्यो नमः, गुरुभ्यो नमः, गुरवे नमः एतादृशं चतुर्थी भवति। यत्र नमः भवति तत्र चतुर्थी विभक्ति एव भवति। नमामि तत्र नमामि, मातरं नमामि। नमामि तत्र नमः शब्दः तिङन्तमस्ति, अतः तत्र द्वितीया भवति। मातरं नमामि, पितरं नमामि, आचार्यं नमामि, आचार्यं नमति, बालकः आचार्यं नमति। तत्र तिङन्त क्रियापदं किमस्ति? तिङन्त अस्ति। अत्र तिङन्त नास्ति। तिङन्त अन्ते तिप् तस् झि, नमति नमतः नमन्ति, नमसि नमथः नमथा, नमामि नमावः नमामः। तत्र किं भवति? द्वितीया भवति। परन्तु नमः शब्दस्य प्रयोगः यत्र वर्तते, नमः शब्दस्य प्रयोगः यत्र वर्तते तत्र चतुर्थी एव भवति। अर्थమైందా? నమః నమామి కన్ఫ్యూజ్ కాకండి. నమః అదేంటి? తింగంత పదం. తింగంత పదం క్రియాపదం అని అనలేదు. మీకు అర్థం కావడానికి నేను చాలాసార్లు క్రియాపదం అన్నాను. ఇది కూడా క్రియనే. నమః కూడా క్రియనే. వింటున్నారా? నమః కూడా క్రియనే. నమః క్రియనే, నమామి క్రియనే. కాకపోతే ఇది తింగంత పదము, అది తింగంత పదం కాదు. నమః అనేది నమః నమో శబ్దరూపం अस्ति. నమః నమో నమః నమః నమం तादृश शब्दरूपम् अस्ति. अत्र नमति तिङन्तपदम् अस्ति। अवगतं? तिङन्तपदं नमः। तिङन्तपदम् अस्ति। तिङन्तपदं नमः। तिङ् इत्युक्ते तिप् तस् झि, सिप् तस् धा, मिप् वस् मस्, ता तां झा, था थां त थां ध्वम् इड् वहिङ् महिङ् ङ अन्त किमस्ति? तिङ् तिङ् सर्वेषु प्रथमपुरुषस्य, द्वितीयपुरुषस्य, प्रथमपुरुषस्य, मध्यमपुरुषस्य, उत्तमपुरुषस्य क्रियापदानि भवन्ति, तत् तिङ् भवति। अतः तत्र यत्र तिङन्तपदमस्ति तत्र द्वितीया भवति, तिङन्तपदं नास्ति चेत् चतुर्थी भवति। ఇక్కడ మీరు అర్థం చేసుకోవాలి. మాతర వందే, మాతరం వందే, వందే ద్వితీయ మాతర వందే శబ్దः క్రియాపదम् अस्ति। वन्दे किमस्ति? क्रियापदं। प्रथमपुरुषस्य एकवचनं, प्रथमपुरुषस्य एकवचनम् अस्ति। अतः वन्दे किमस्ति? प्रथमपुरुषस्य तिङन्तपदम्। अतः अत्र किं भवति?
मातरं द्वितीया विभक्ति भवति, परन्तु नमः क्रियापदमस्ति, परन्तु तिङन्तपदं नास्ति. నమః అనే శబ్దము అక్కడ అదేంటి తింగంత పదం కాదు, తింగంత పదము కాదు. కాబట్టి అక్కడ మనకు చతుర్థి వస్తుంది. నమః కేవలం నమః. ఋషిభ్యో నమః, గురుభ్యో నమః, ఆచార్యేభ్యో నమః, దేవేభ్యో నమః, నమో నమో వెంకటేశాయ, నమః ఈశ్వరాయ, నమః శంభవాయ చ. అత్ర ఎత్ర నమః భవతి తత్ర చతుర్థి భవతి. परंतु नमति नमतः नमन्ति नमसि नमतः नमथा नमामि नमावः नमामः अत्र चतुर्थी न भवति. किं भवति? तिङन्तपदयुक्त किं भवति? तिङन्तपदयुक्तेन कः विभक्तिः? कः विभक्तिः? द्वितीया विभक्ति. ईश्वरं नमामि, पितरं नमामि, मातरं नमामि, गुरुं नमामि, सरस्वतीं नमामि. అవగతం? నమామి అని ఎక్కడైతే తింగంత ప్రక్రియ ఉందో అక్కడ ద్వితీయ విభక్తి. తింగంత ప్రక్రియ లేని నమఃలో తింగంతం లేదు. తీతః అంతి అనేది ఉందా అక్కడ? లేదు. కాబట్టి దానితోనే చతుర్థి. అందుకే ఇక్కడ నమ ధాతోహ అని చెప్పలే, నమ ధాతు, నమ ధాతోహ చతుర్థి భవతి అనలే. నమః శబ్దస్య యోజనాయ అంటే నమః శబ్దముతో కలిసి ఉన్నప్పుడే చతుర్థి. నమః శబ్దంలో కలిసి ఉన్నప్పుడే చతుర్థి. అవగతం? సర్వేషాం కృతే అవగతం నా అవగతం? రాఘవ మహోదయ, आचार्य महोदय द्वितीया न वदतु. नमः चतुर्थी भवति. नमामि वंदे मातरं गीतमस्ति. वंदे मातरं तत्र मातरं द्वितीया विभक्ति अस्ति. मातरं द्वितीया अस्ति, अतः तत्र क्रियापदम् अस्ति. वंदे वंदे प्रथम पुरुषस्य एकवचनम्. आत्मनेपदी वंदे, वंदे वंदेते वंदन्ते एतादृशं भवति तस्य रूपम्. अग्रे चलामः. तुमुन् प्रत्ययस्य कस्य विभक्तेः प्रयोगः वर्तते? तुमुन् पठितुं, अत्र कस्य विभक्ति प्रयोगः वर्तते? प्रयोजनं किमस्ति? पठितुम्. अहं पठितुं विद्यालयं गच्छामि. अत्र पठितुं अत्र पठितुम् एतस्य प्रयोजनस्य कस्य विभक्तेः प्रयोगं भवति? चतुर्थी विभक्ति अस्ति. चतुर्थी. अहं पठनाय विद्यालयं गच्छामि. अहं पठनाय विद्यालयं गच्छामि. अस्तु, अवगतम्? अवगतं महोदय. अन्यदपि अस्ति. चतुर्थी विभक्तेः कृते अन्य प्रयोगं बहु वारं वयं कृतवन्तः कुर्मः. तद् किमस्ति? देवदत्तस्य कृते, यज्ञदत्तस्य कृते, चन्द्रकलायाः कृते, राघवेन्द्राय कृते, राघवेन्द्रस्य कृते तत्र षष्ठी विभक्तेः कृते योजनाय अपि चतुर्थी भवति. षष्ठी तत्र चतुर्थी तुमुन् प्रयोगे अपि चतुर्थी विभक्ति भवति. अर्थः पठनार्थं गच्छति, भोजनार्थं गच्छति, क्रीडनार्थं गच्छति. अर्थ शब्दस्य युक्ते अर्थ योजनाय अपि, अर्थ शब्दस्य योजनाय अपि चतुर्थी विभक्ति भवति. कृते योजना षष्ठी विभक्तेः कृते योजनाय अपि चतुर्थी भवति. तुमुन् प्रत्ययस्य अर्थः अपि चतुर्थी विभक्ति भवति. చతుర్థిలో మనము 4 రకాలుగా వాడుతున్నాం. చతుర్థి విభక్తిని ఎన్ని రకాలుగా వాడుతున్నాం మనము? 4. ఒకటేంటి? తుమున్. అహం పఠితుం గచ్ఛామి, అహం పఠితుం విద్యాలయం గచ్ఛామి. అత్ర అహం పఠనాయ విద్యాలయం గచ్ఛామి अपि शुद्धमस्ति.
पठितुं पठनाय हम्म, अहं तुम पठनस्य कृते विद्यालयं गच्छामि तदपि शुद्धं कृते अहं पठनार्थं विद्यालयं गच्छामि तदपि शुद्धं పఠనార్థం నాలుగు రకాలుగా మనము ఉపయోగించొచ్చు పఠితుం బహెన్జీ పఠనార్థం మూడవది ఒకసారి చెప్పండి. పఠితుం పఠితుం పఠనాయ పఠనాయ పఠనార్థం పఠనस्य कृते पठनस्य कृते चतुर्थी प्रयोजनम् अस्ति अत्र चत्वारः प्रकाराः सन्ति चतुर्थी प्रयोजनाय तुमुन् प्रयोगः अस्ति अर्थ प्रयोगः अस्ति अन्यद् कृते षष्ठी विभक्तेः कृते योजनाय अन्यद् चतुर्थी विभक्ति अवगतम् अवगतं न अहं भोजनालयं गच्छामि पठनाय विद्यालयं गच्छामि पठितुं भोक्तुं भोजनशालां गच्छामि भोजनस्य कृते भोजनशालां गच्छामि भोजनाय భోజనాలయం గచ్చామి అంటే చతుర్థి విభక్తి నేరుగా వాడొచ్చు షష్ఠిలో కృతే ఉపయోగించి వాడొచ్చు లేదా అర్థమని కూడా వాడొచ్చు లేదా తుమున్లో భోక్తుం పాతుం ఖాదితుం అర్థమైందా నాలుగు రకాలుగా మనం చతుర్థి విభక్తిని వాడొచ్చు చతుర్థిలో అంటే ఈ నాలుగు రకాలు వాడిన చతుర్థి విభక్తి అన్నట్టు చతుర్థి ప్రయోజనం చతుర్థి విభక్తిగా చతుర్థి ప్రయోజనం కొరకు అనే ప్రయోజనం ఏదైతే ఉందో అది నాలుగు రకాలుగా మనము వాడొచ్చు నిత్య జీవితంలో పఠితుం విద్యాలయం గచ్చతి క్రీడితుం క్రీడాంగణం గచ్చతి క్రేతుం आपणं गच्छति श्रोतुं किमपि गानकार्यक्रमस्थलं द्रष्टुं चलनचित्रं द्रष्टुं चलनचित्रशालां गच्छति किमपि भवेत् तुमुन् प्रत्ययः तस्य प्रयोजनमपि चतुर्थी तस्य प्रयोजनं तुमुन् प्रयोजनमपि चतुर्थी विभक्ति चतुर्थी विभक्तेः यत् प्रयोजनम् अस्ति तत् प्रयोजनं तुमुन् अर्थे अस्ति षष्ठी विभक्तेः कृते योजनाय अपि वर्तते అంటే చతుర్థి విభక్తితో ఏ ప్రయోజనం ఉందో ఈ మూడింటి ద్వారా కూడా ఆ ప్రయోజనం మనకు నెరవేరుతుంది అవగతం అర్థం సమానః అవగతం అర్థం సమానః అర్థః సమానः నార్థం సంపూర్ణం అర్థః సమానः अस्तु अत्र एकं वाक्यं पठामि अहम् अलं मल्लो मल्लाय अत्र समर्थः एकः पर्याप्तम् एकः असमर्थः एकः शब्दः कः शब्दः शुद्धमस्ति अलं मल्लो मल्लाय अलं समर्थः शुद्धं समर्थः अलं किमस्ति समर्थः अलं किमस्ति अत्र समर्थः भवतः कृते 10 अङ्काः आचार्य महोदय अहं प्रदास्यामि भवान् अभिनन्दनीयः धन्यवादः अन्यः कः वक्तुम् इच्छति अग्नि शब्दस्य चतुर्थी विभक्ति एकवचनरूपं किमस्ति अग्नि शब्दस्य चतुर्थी विभक्तेः एकवचनरूपम् अग्नि शब्दस्य चतुर्थी विभक्तेः एकवचनरूपं सर्वे कार्यक्रमे पठन्ति आहुति ददति सर्वे अग्नये स्वाहा सर्वे प्रतिदिनं पठन्ति पुनरपि विस्मरन्ति अग्नि अग्नये कवि कवये एकम् अहं प्रेषितवती रामः प्रथमः एतादृशम् एकः महोदयः गीतं गीत्वा स्थापितवान् बहु सम्यक् बहु रुचिरम् अस्ति तत् सर्वे श्रुतवन्तः
रामः रामौ रामाः प्रथमा रामं रामौ रामान् द्वितीया रामेण रामाभ्यां रामैः तृतीया एतादृशं सङ्गीतरूपेण सम्यक् गीतवान् सः अहं एतादृशं दृष्टवती भवती भवती यथा प्रेषितवती अहं प्रयत्नं कृतवती परन्तु न श्रुतवती तत्र पास्वर्ड् जीमेल् किमपि अस्ति तस्मिन् अहं न शक्नोमि द्रष्टुं न शक्नोमि अहं पास्वर्ड् न तद् रामः तत्र रामौ रामः लागिन् किमपि नास्ति पृच्छति कंप्यूटर् तदर्थमहं न शक्नोमि तद् करणम् अस्तु अस्तु चिन्ता नास्ति सम्यक् गीतवान् सः राघव महोदय भवान् श्रुतवान् आम् आम् माताजि बहु सुन्दरः अस्ति तादृशं वयमपि शब्दरूपान् तादृशं कण्ठस्थं कुर्मः बहु सम्यक् भजन भवति तादृशं भजनगीतं भवति तादृशम् अस्ति अतः तादृशम् अभ्यासं कुर्वन्ति रामः रामौ रामः प्रथमा तादृशं कवि कवि कवयः प्रथमा कविं कवि कवीन् द्वितीया एतादृशम् अभ्यासं कुर्वन्तु बहु सम्यक् आगच्छति कण्ठस्थ कृते कठिनं न भवति बेङ्गलूरुतः अस्ति सः महोदयः बहु सम्यक् रोचते मह्यं रोचते तादृश सन्निवेशः अस्तु सोमाय स्वाहा अत्र एकवारं शृण्वन्तु सोमाय स्वाहा सोमशब्दस्य लिङ्गं किम् सोमाय स्वाहा सोम शब्दः पुल्लिङ्गे अस्ति स्त्रीलिङ्गे अस्ति नपुंसकलिङ्गे अस्ति सोमाय स्वाहा पुल्लिङ्ग सोमः पुल्लिङ्ग माताजि सोमः उत्तमं शुद्धम् अत्र एकं वाक्यं वदाम्यहं बालकः मातुः नमति एतस्मिन् वाक्ये मातुः शब्दस्य प्रयोगः शुद्धम् अशुद्धम् बालकः मातुः नमति अत्र मातुः शब्दस्य प्रयोगः शुद्धमस्ति अशुद्धमस्ति अशुद्धमस्ति शुद्धं किमस्ति मातरं मातरं वन्दे मातरं मातरं नमामि मात्रा न भवति तृतीया न भवति मात्रा तृतीया अस्ति मातरं द्वितीया विभक्ति अत्र एकं वाक्यं शृण्वन्तु 20 अङ्काः ददातु मां 20 अङ्काः ददातु मह्यं ददातु मह्यं అందుకే తెలుగును దృష్టిలో పెట్టుకొని చేస్తే ఈ పొరపాట్లు అవుతుంది ఒక చిన్న ఉదాహరణ తెలుగులో చెప్తా మీకు పాపం మా ఇంట్లో అద్దెకుండే వాళ్ళకి తెలుగు వచ్చేది కాదు మీ వదినకు ఎంతమంది పిల్లలు 2 అనేది 2 అంటే మేము పగలబడి నవ్వేవాళ్ళం పశువులకు 2 కుక్క పిల్లలు 3 కుక్క పిల్లలు కానీ మనుషులకు 2 ఉంటారు 2 ముగ్గురు ఎంతమంది పిల్లలు అనేది చెప్పడానికి 2 పిల్లలు అనేది ఇక మేము పగలబడి అట్లా అవుతుంది మన భాష ఒకవేళ మనకు భాష నియమాలు తెలియకపోతే अन्य विनोद संस्कृतेः रक्षणाय स्पृहयति वाक्यं शुद्धं वा अशुद्धं विनोद संस्कृतेः रक्षणाय स्पृहयति माताजी एकवारं वदतु विनोद संस्कृतेः रक्षणाय स्पृहयति शुद्धमस्ति आचार्युलु महोदयाय संस्कृतं रोचते आचार्युलु महोदयाय संस्कृतं रोचते अत्र कृते शब्दस्य कृते शब्दः योजयित्वा वाक्यप्रयोगं कुरु
अत्र अहं किं वदामि आचार्युलु महोदयाय संस्कृतं रोचते अत्र कृते संयोज्य वाक्यनिर्माणं कुरु आचार्युలు महोदयस्य महोदयस्य आचार्युलु महोदयस्य महोदयस्य कृते कृते आचार्युलु महोदयस्य कृते संस्कृतं बहु रोचते अधुना अद्य सम्प्रदानकारकं सम्यक् वयं सम्पूर्णं कृतवन्तः अपादानकारकस्य प्रयोगः अपि अभवत् सम्प्रदानकारकस्य प्रयोगः अभवत् अभ्यासः अभवत् शेषकारकाणि कति सन्ति अपादानम् अभवत् सम्प्रदानम् अभवत् शेष कति कति सन्ति करणम् अधिकरणं कर्ता कर्म कर्तकारकं कर्मकारकं करणकारकं करणकारकस्य सूत्रं किमस्ति अधिकरणकारकं शेषकारकानि अभ्यासः भविष्यति सम्पूर्णानि अपादानं भवेत् सम्प्रदानं भवेत् शेषकारकानि एतादृशं भवतु केवलमात्रं शेषकारकानाम् अभ्यासः भवतु किमिच्छन्ति सर्वे किमिच्छन्ति अभ्यासः कथं भवेत् मिलित्वा भवेत् पृथक् शेषकारकानाम् एव अभ्यासः भवेत् अस्तु चिन्ता नास्ति अपादानम् अभवत् सम्प्रदानम् अभवत् साधकतमं करणम् एकं आधारो अधिकरणम् एकं कर्तुरीप्सिततमं कर्म एकं स्वतन्त्रः कर्ता एकं चत्वारि कारकानि सन्ति तेषाम् अभ्यासः श्वः भवति सम्प्रदानं पुनः पठितुं न इच्छन्ति प्रतिदिनं सम्प्रदानस्य एव वयं व्यवहारं कुर्मः सर् गुरुभ्यो नमः मह्यं रोचते बालकाय विद्यां ददाति एतादृश सम्प्रदानं बहु बालकः पठितुं विद्यालयं गच्छति सः वृक्षाय जलं ददाति वृक्षस्य कृते जलं ददाति प्रतिदिनं भवति अस्माकं जीवने सम्प्रदानम् अपादानमपि प्रतिदिनं भवति न भवति चिन्ता नास्ति श्वः भवन्तः इच्छा एव पूर्णं कारयामि अहं श्वः चत्वारि कारकाणि सम्यक् पठित्वा आगच्छन्तु अहं पुनः प्रेषयिष्यामि सम्यक् अधुना पञ्चवादने पञ्चवादनम् अस्ति स्वामी दयानन्द विषये पठन्तु यदि शङ्का अस्ति चेत् पृच्छ कारकविषये शङ्का अस्ति किमपि प्रष्टुम् इच्छन्ति पृच्छन्तु सम्यक् सर्वे समाधानं दत्तवन्तः सर्वेषां कृते अभिनन्दनम् आशीर्वचनमस्ति सर्वे अभिनन्दनीयाः सन्ति अस्माकं समूहे सर्वे उत्तमाः न अधमाः सर्वे उत्तमाः यथा राज तथा प्रजा यथा अध्यापकः तथा शिष्याः यदि अहं भवतां कृते वेदाश्री अस्तु शङ्का अस्ति
या किमपि प्रष्टुम् इच्छन्ति एवमेव अहम् उक्तवती यथा राजा तथा प्रजा यथा अध्यापकः यदि अहम् उत्तमः न वदामि अहमपि उत्तमो न अस्मि अतः सर्वे उत्तमाः अहमपि उत्तमः सम्यक् एव सम्यक् माताजि अस्तु दयानन्दविषये वक्तुम् इच्छन्ति अस्मिन् कारकविषये अपि कारकविषये यदि शङ्का अस्ति चेत् पृच्छन्तु चन्द्रकला भगिनी भवती दयानन्दविषये अभ्यासं कृत्वा आगतवती आम् भगिनी वदतु वदतु सर्वेभ्यो नमः अहं ऋषि दयानन्दस्य महत्त्वं विषये वक्तुं शक्नोमि ऋषि दयानन्दः चतुर्वेदान् साङ्गोपाङ्ग अध्ययनं कृत्वा उत्तममानव निर्माणार्थं 16 संस्कारविधि रचितवान् स्त्री शूद्रायां वेदपठनं निवारणं निष्कासितवान् स्त्रियः शूद्राः सर्वान् अपि वेदपठनार्थम् अर्हामः इति उक्तवान् स्त्री जनोद्धारणार्थम् अत्यन्तकृषि कृतवान् ऋषि दयानन्दः श्रीविद्यार्थं वितन्तुविवाहार्थं गोवध निषेधार्थं भारतदेश होराटार्थं प्रेरकः आसीत् सः स्वराज्यं न जन्म हक्कु इति निनादमपि उक्तवान् सः कोऽपि किमपि मां दण्डयति अहं न चिन्तयामि मम सत्यप्रचारायां मम अङ्गुल्यानि दहनं करोति चेत् अपि अहं तत् वेदनाम् अनुभवामि कुत्र कुत्र विषवृक्षान् भवति तत्र तत्र अहं परशुव इव भवित्वा मम अङ्गुल्या निष्कासयामि मम अङ्गुल्यान् तान् निष्कासयामि परन्तु अहं न बिभेमि अहं केवलम् एकम् ईश्वरम् एव बिभामि कुत्रापि अहं न बिभेमि इति उक्तवान् ऋषि दयानन्दः एकवारं ऋषि दयानन्दः एका महिलां पश्यति एका महिला नद्यां तिष्ठ्वा बहुकालं तिष्ठति तत् दृश्यं दृष्ट्वा ऋषि दयानन्दः तां पृच्छति भवती किमर्थं बहुकालपर्यन्तं नद्यामेव तिष्ठति इति सा महिला वदति तस्याः पुत्रिकायाः मृत्युः अभवत् मम पुत्रिकां खननं कृत्वा अहं स्नानार्थम् अस्मिन् नद्यां तिष्ठामि किमर्थम् इत्युक्ते एकमेव मम वस्त्रमस्ति तदर्थम् अहं तत् ఏమంటారు బహింది ఎండబెట్టడానికి అది ఆరేంత వరకు అహం నద్యామేవ తిష్టామి इति उक्तवती तस्मिन् समये ऋषि दयानन्दः अति वेदना अनुभवं करोति मम भारतदेशस्य परिस्थिति एवम् अस्ति इति बहु बाधा अनुभूतवान् तदा सः
प्रति विषये अपि अस्माकं देशस्य कृते चिन्तनं कृत्वा अस्माकं देशस्य ऋणं सः कृतवान्। अतः सः तस्याः वयं शिष्याः स्म अस्मि वा तस्याः शिष्याः वयं सर्वे। अतः तस्याः ऋणं वयं अस्माकम् उपरि अस्ति। वयं ऋषि दयानन्दस्य इव वयमपि अस्माकं देशस्य ऋणं कुर्मः इति मम वाक्यम् अस्ति। बहिन्जी मम धन्यवादः, सर्वेभ्यो मम धन्यवादः। अस्तु भगिनी, यत्र कुत्र दोषाः सन्ति परन्तु सम्यक् भवत्याः स्वीय रचना अस्ति, स्वीय अनुवादमस्ति, बहु सम्यक् अस्ति। यत्र कुत्र दोषाः सन्ति भवेयुः चिन्ता नास्ति, अभ्यासेन दोषाः दूरं गच्छन्ति। चिन्ता स्वराज्यं मम जन्मसिद्ध अधिकारः। यत्र भवती संस्कृतं जानाति तत्र तेलुगु भाषा शब्दानपि प्रयोज्य सम्यक् उक्तवती। भवत्याः कृते अभिनन्दनम् अस्ति, भवती अभिनन्दनीया अस्ति। पुनः एकवारं भवती पश्यतु, तत्र दोषाः द्रष्टुं शक्नोति, यदि पश्यति भवती तदा नोट् करोतु। अस्तु अस्तु अस्तु, भवती सम्यक् उक्तवती, चिन्ता नास्ति। यत्र कुत्र भवति चिन्ता नास्ति। अन्यः राघवेन्द्र महोदय, भवान् किमपि वक्तुं शक्नोति? राघव महोदय। आम् माताजि। वदतु भवान्। वदतु। अहं न सिद्धः अस्मि माताजि। श्वः वदतु। श्वः प्रयत्नं करोमि। 6 वाक्यान् लिखित्वा प्रयत्नं करोतु। श्रद्धाञ्जलि भवति, अस्माकं संस्कृताभ्यासः अपि भवति। शारदा भगिनी, भवती वक्तुं शक्नोति? आचार्य महोदय, भवान् वदतु। सर्वेभ्यो अहम् एव 4 वाक्यान् वदामि। न वदतु, चिन्ता नास्ति, लक्ष्मणार्य महोदय भवान् सिद्धं भवतु। श्री दयानंद महर्षि एकः महावेदज्ञानः वेदज्ञानी एव तस्य वेदप्रचारात् अद्य पुनः गुरुकुलः च वेदविद्या भवति। सम्यक् माताजि? सम्यक्। महर्षि दयानंद अस्माकं ईश्वराय बहुधा उक्तवान्, अतः अस्माकं मुक्तिं प्राप्तवन्तं प्रयोजनं मुक्तिं प्राप्तुं प्राप्नोति। कः मुक्तिं प्राप्नोति? यः योगाभ्यासं करोति सः मुक्तिं प्राप्नोति। एवमेव अभ्यासं कुर्मः, शब्दज्ञानं भवति, तदा मुक्ति न भवति। तस्य कृते अभ्यासः अनिवार्यमस्ति। मानवः उत्तमजीवनं कथं कर्तुं महर्षि बोधनां कृतवान्। धन्यवादः। बहु उत्तमं। भवान् प्रथमश्रेण्याम् अस्ति। आचार्य महोदय, भवान् किं
कच्छप सदृशः धन्यवादः शेषः शीघ्रं चलित्वा तत्रैव भवान् कच्छप सदृशः शनैः चलित्वा गम्यं प्राप्नोति भवान् बहु सम्यक् अधुना लक्ष्मणार्य महोदय लक्ष्मणार्य मंचिर्याल लक्ष्मणार्य महोदय ह्यस्तने न उक्तवान् दयानन्द विषये वदतु भवान् किमपि न वदति दयानन्दः युगपुरुषः दयानन्दः वेदोद्धारकः दयानन्दः समाजसुधारकः చిన్న చిన్న వాక్యాలు మనం చెప్పొచ్చు దయానందః సత్యార్థ ప్రకాశస్య గ్రంథకర్త చిన్నగా చెప్పొచ్చు మనం अहं श्वः वक्तुमिच्छति वदामि गुरुमाताजी माताजी राघव महोदयः अहं वदामि माताजी वदतु अहं महान् श्री दयानन्द महर्षि दयानन्दस्य स्तुति करोमि माताजी करोतु बहु सम्यक् परित्राणाय वेदानां विनाशाय च पाखण्डनानां वेद संशोधनार्थाय दयानन्दस्य जन्मनां महर्षि दयानन्दः वेद वेदांगः कोविदः दर्शनाचार्यः महायोगी महातपस्वी ऋतंबरा प्रज्ञवान् ज्ञान तपो योग बल संपन्नः परमहंसः परिव्राजकाचार्यः गौरक्षकः पंचमहायज्ञ प्रचारकः महर्षि दयानन्दः 40 ग्रन्थान् रचितवान् महर्षि दयानन्दस्य सिद्धान्तः इति सत्यं ग्रहीतुम् असत्यं त्यजितुं सच्चाद प्रकाश नाम त्यक्तुम् असत्यं त्यक्तुं सच्चाद प्रकाश सत्यं ग्रहीतुं माताजी असत्यं त्यक्तुं सच्चाद प्रकाश नामक ग्रन्थं रचितवान् एतत् आर्यस्य माननीय सुप्रसिद्ध ग्रन्थः अस्ति विश्वमानवाः ईश्वरस्य सन्तानम् इति वदितवान् गुण कर्मात् वर्णः भवति न जन्मतः जन्मेन सर्वे समानः जन्मतः सर्वे शूद्राः गुणकर्मात् वर्णः भवति आत्मनित्यः देहमनित्यः वेदः विश्वविद्यानां परमप्रमाण ग्रन्थः दयानन्दः नारीजनस्य पूज्यस्थानं दत्तवान् इति माता नारीजनस्य कृते नारीजनस्य महिलानां कृते पूज्यस्थानं महिलानां कृते